अथ चतुर्थोध्याय कंस के हाथ से छूटकर योग माया का आकाश में जाकर भविष्यवाणी करना। श्री शुक उवाच बहिरंतः पुरद्वार सर्व पूर्ववदावृत ततो बाल ध्वनि श्रुत्वा गृहपाल समुत्थितः तेत तूर्णमुपव्रज्य देवक्या गर्भजन्म तत् अचक्षुर्भोजराजाय जदुद्विघ्न प्रतीक्षते सत्तल्पातूर्णमुत्थाय कालोऽयमिति बिह्वलः सूतिगृहमगातूर्णम् प्रस्खलन् मुक्तमूर्धजः तमाह भ्रातरम् देवी कृपणा करुणम् सती स्नुषेयम् तव कल्याण श्रियम् माहन्तुमर्हसि बहवो हिंसिता भ्रातः शिशवः पावकोपमः त्वया दैवनिसृष्टेन पुत्रिकैका प्रदीयताम् नन्वहम् ते ह्यवर्जा दीना हत्सुता प्रभो दातुमर्हसि मन्दाया अंगे माम चर्माम प्रजाम। श्री शुक उवाच उपगुह्यात्मजामेवं रुदत्या दीन दीनवत् याचितस्ताम विनिर्भर्स्य हस्तादाचिच्छिदे खलः ताम गृहीत्वा चरणयोर्जातमात्रां श्वशुः सुताम् अपोथयच्छिला पृष्ठे स्वार्थोन्मूलित सहृदः सा तदहस्तात् समुत्पत्त्य सद्यो दिव्यम्बरम् गता अदृश्यतानुजा विष्णु सायुधाष्ट महाभुजा दिव्यस्रग्गम्बरालेप रत्नाभरणभूषिता धनुशूलेषु चर्मासि शङ्खचक्र गदाधरा सिद्धचारण गन्धर्वैरप्सरा किन्नरोरगैः उपाहृतोर्बलिभिः स्तूयमानेदमब्रवीत् किं मया हतया मन्द जातः खलु तवान्तकृत् जत्रो क्वा पूर्वशत्रुर्माहिंसिः कृपणान्वृथा इति प्रभासतम् देवी माया भगवती भुवि बहुनामनिकेतेषु बहुनामा बभूवः तया विहितमाकर्ण्य कंसः परमविस्मितः देवकीम् वसुदेवम् च विमुच्य प्रसृतो ब्रवीत् अहो भगिन्यहो भाम मया वाम्बत पाप्मना पुरुषाद इवापत्यम् बहवो हिंसितः सुतः सत्वहम् त्यक्तकारुण्यस्त्यक्त ज्ञाति सुहृत्खलः कान् लोकान् वै गमिष्यामि ब्रह्मेव मृतः श्वसन् दैवमप्यनृतम् वक्ति न मर्त्या एव केवलम् यद्विश्रम्भादहम् पाप श्वशुर्निहतवान् शिशुन् मा शोचतम् महाभागौ आत्मजान् स्वकृतम् भुजः जन्तवो न सदैकत्र दैवाधीनास्तदासते भुवि भौमानि भूतानि यथा यान्तपयान्ति च नायमात्मा तथैतेषु विपर्येति यथैव भूः यथा नैवं विदो भेदो यत आत्मविपर्ययः देहयोगविजोगौ च संसृतिर्न निवर्तते तस्माद् भद्रे स्वतनयान् मया व्यापादितानपि मानुषो च यतः सर्वः स्वकृतं विन्दते वशः यावद् हतोऽस्मि हन्तास्मि इत्यात्मानं मन्यते स्वधृक् तावत् तदभिमानज्ञो बाध्यबाधकतामियात् समध्वं मम दौरात्म्यं साधवो दीनवत्सलः इत्युक्त्वा श्रुमुख पादौ श्यालः श्वश्रो रथाग्रहीत् मोचयामास निगडाद् विश्रब्ध कन्यका गिरा देवकीं वसुदेवं च दर्शयनात्मसहृदम् भ्रातुः समनुतप्तस्य क्षन्त्वा रोषम् च देवकी व्यसृजद्वसुदेवश्च प्रहस्यतम् वाचः एवमेतन्महाभाग यथा वदसि देहिनाम् अज्ञानप्रभुवाहम् धीः स्वपरेति भिदाजतः शोकहर्षभयोद्वेष लोभमोहमदान्वितः मिथो घ्नन्तम् न पश्यन्ति भावैर्भावम् पृथग्दृश। श्रीशुक उवाच कंस एवं प्रसन्नाभ्याम विशुद्धं प्रतिभासितः देवकी वसुदेवाभ्याम अनुज्ञातो विशद्गृहम् तस्याम रात्र्याम व्यतीतायाम कंस आहूय मन्त्रिणः तेभ्य आचष्ट तत्सर्वं जदुक्तं योगनिद्रया आकर्ण भर्तुर्गदितं तमूचुर्देवशत्रवः देवान् प्रतिकृतामर्षा दैतेया नाति कोविदा एवं चेत्तर्हि राजेन्द्र पुरग्राम ब्रजादिषु अनिर्दशान् निर्दशांश्च हनिष्यामुद्यवैशिषुन् किमुद्यमैः करिष्यन्ति देवः समरभीरवः नित्यमुद्युग्नमनसो ज्याघोषैर्धनुषस्तव अस्य तस्ते शरभ्रातैः हन्यमानः समन्ततः जिजीविषव उत्सृज्य पलायन् पराययुः।
केचित् प्राञ्जलयो दीनान्यस्त शस्त्रादिवौकशः मुक्त कच्छ शिखा केचित् भीतास्म इति वादिनः न त्वं विस्मित शस्त्रास्तान् विरथान् भय संवृतान् हंस्यन्यासक्त विमुखान् भग्नच्चापान् युध्यतः किं क्षेम सूरैर्विबुधे रसंयोग विकथन रहो जसा किं हरिणा शम्भुना वा वनौकसा किमिन्द्रेणाल्पवीर्येण ब्रह्मणा वा तपस्यता तथापि देवाः सापत्न्यानुपेक्ष्या इति मन्महे ततस्तन्मूलखनने नियुङ्क्षस्व अस्माननुव्रतान् यथा मयोङ्गे समुपेक्षित निर्भिर्न शक्यते रूढपदश्चिकित्सितुम् यथेन्द्रिय ग्रामोपेक्षितस्तथा रिपुर्महान् बद्धबलो न चाल्यते मूलम् हि विष्णुर्देवानाम् यत्र धर्मः सनातनः तस्य च ब्रह्मगो विप्रास्तपो यज्ञः स दक्षिणः तस्मात् सर्वात्मना राजन् ब्राह्मणान् ब्रह्मवादिनः तपस्विनो यज्ञशीलान् गाश्च हनुम हविर्दुघः विप्रा गावश्च वेदाश्च तपः सत्यम् दमः शमः श्रद्धा दया तितिक्षा च कृतवश्च हरिस्तनुः स हि सर्वसुराध्यक्षो यसुरद्विगुहाशयः तन्मूला देवताः सर्वाशेश्वराः स चतुर्मुखः अयम् वै तद्वधोपायो यदृषीणाम् विहिंसनम् श्रीशुक उवाच एवम् दुर्मन्त्रिभिः कंसः सह सम्मन्त्र दुर्मतिः ब्रह्म हिंसाम् हितम् मेने कालपाशावृतोऽसुरः सन्दिश्य साधु लोकस्य कदने कदन प्रियान् कामरूपधरान् दिक्षु दानवान् गृहमाविशत् ते वै रजः प्रकृतयस्तमसा मूढचेतसः सताम् विद्वेषमाशेरु रारादागतमृतवः आयुः श्रियम् यशो धर्मम् लोकानाशिष एव च हन्ति श्रेयांसि सर्वाणि पुंसो महदतिक्रमः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् दशमस्कन्धे पूर्वार्धे चतुर्थोऽध्यायः।